जगदीश्वर मे प्रसीद। ॐ मा विश्वतः विश्वतो मुखो विश्वतो बाहुरस्वा। ॐ रामो राजमणि सदा विजयते। रामं रमेशं भजे, रामेण वियतानि सा। रामे चित्तलया सदा भवतु मे। ओ राम परा सर्वज्ञा भवन्न चित्तिनुगुणा सर्वाश्रये संस्थिता दुर्गेया सुदुरात्मभिः समुनिभिः ध्यानास्पदं प्राप्तया शक्त्या त्वया त्रिगुणया परिपसवर्णे मनसा स्मरामि। शुक्लां ब्रह्मविचारसार परमामात्यं जगद्व्यापिणीं वीणा पुस्तकधारिणीम् अभयां स्थितां वन्ददां शारदां यौतौ सरौ मुक्तास्तिमालाधरौ कारि गोवाहनौ द्वित्रक्षौ वरिदक्षयज्ञमथनौ श्रीशैलदावल्हरताभुमौ हर्यरौ श्रीवत्सगङ्गाधरौ सुवाङ्गं लक्ष्मीकान्तं कमलनयनं योगिनमस्ताकारकरालवत्सकल श्रीकालिकायै नमः। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीर्वेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं सरसा चतुर्भुजं जपकुसुमसङ्कासराय कुर्महे समे कामान् कामकामाय। चन्दनं साति।